ब्रह्मतेजोत्कारणम् इति चक्रम् शीलम् तमागवाहशरीरणीम् नायम् शुष्कैरथा सान्द्रेणोऽथमरीहति दानवा मायास्मै यद्विरोधत्वो मृत्युन्नैवादृशुष्कयोः अधोऽन्यचिन्तयन्नि चिन्तनीयस्ते उपायो मखवण्डिवो ताम् देवि गिरमाकर्ण्यमध्वान् समागिताम् व्याळिन्तेनोपायमुभयात्मकम् न शुष्केण न जात्रेण ध्यानमुजेशिरादम् दुष्टवर्मुनिगणः माल्यैषावागिरन् विभुम् गन्धर्वमुख्यो जगातु विश्वावसुपुरावसुदेवतं दुभयोमेतं नर्तक्यं नरदुर्मुदा अन्यतेवं प्रजद्वन्द्वन्वायुव्यमरणादियान् सूदयामासुरस्रौभीय मृगान् केसरणो यथा ब्रह्मणा प्रेषितो देवं देवर्षिन्नारदो नृपावारयामास विबुधान् दृष्ट्वा दानवसंक्षयम् नारद उवाच श्रीकृष्ण हरे भोर्भि अमृतं प्राप्तं नारायणं श्रीः श्रिया समेधा सर्व उवारमत विग्रहान् श्रीशुक उवाच संयम्यान् ब्रह्मं मामेन्दो निर्वजान् उपगीयमानानुचरे ययुः सर्वे त्रिविष्टं ये अवशिष्टारणे तस्मिन् नारदानुमतेन ते कैर्विघ्नमादाय गिरिमुपागमन् तथा विद्यावान् विद्यमानशिरोधा भुजनाय